हर हर महादेव। सत्यनारायण भगवान का कथा होने वाला है मैरिज एनिवर्सरी के उपलक्ष्य में। आमानो भद्राकृतभूयायन्तो विश्वदोयदपदाशो अपरिदासौ जीवाणो यथा तस्मिन् हृदयसन्दनदैवो रक्षितारो दिवि दिवि देवानां भद्रासुमतीर्यतां देवानां पुङ्ग्रातीरवीनो निवर्तितां देवानां सख्यामुपसेतिभावयं देवानाम् आयुर्विदो जीविसेतुर्ब्रह्माणि विदाहु महे वयं भगमितं दक्षमसदमार्यमनं वरुणागुं सोममस्याचनस्पतिनो सोमग मयस्कर्ता तन्नो वातो मय भूवातो बीजं तन्माता विद्युतस्तावदेवानां सोमोऽसु सोमयो भुवस्तस्यास्पदं दिष्णामं दविषाणं रक्षिता वायोर्दब्धा शुष्का हरियम्मा शुष्णयन्त्रवृत्रवाः शुष्णपूका विश्ववेदाः स्वस्तिरस्तारक्षदेवी स्वस्तिनो बृहस्पति ददातु विघ्नस्वकर्ता पृथ्वीमातरः सञ्जमानो वित्तेषु जगमय अग्निर्देवा मनवासुर्जगतो विष्णुदेव अवसागमन्याभद्रं देव भद्रं पश्यमाक्षु यत्र अस्मै रङ्गे सुष्मांसे मयि देवी सञ्जतायो देव यत्र नश्यत्राजनसन्तरुणामापुत्रासो यद्विद्वोवन्तीमानो मध्यारिरिक्तावृतं समाता सविता सपुत्र विश्वदेव अदिति पञ्चरार्जमित्तं दीर्घायित्वाबलाय वर्षसे सुप्रजाय स यतो जीव सरद सतम भाई हाथ में चावल को रखिए, दाहिने हाथ से ऊपर दो दाना ऊपर नीचे। ओम जो शांति अंतरिक्ष शांति पृथ्वी शांति आपा शांति औषधया शांति वनस्पतया शांति विश्वदेवा शांति ब्रह्मा शांति समगं शांति सामा शांति रिधि शांति शुभ शांति शांति शांतिर्भवतु। अम्मतो अथा कुरु प्रजाभ्यो अभ्यं शुभ शांति भवतु। श्री रोड के इसके आगे थोड़ा सा करके गिराइए। ओम श्री महागणाधिपति गणपतये नमः। लक्ष्मी नारायण उमामहेश्वराय वाणी देवरूपस्त्वं कर्म साक्षी विधिविहिता यावत् कर्म समाप्ति अस्या तावत् त्वं सोऽये श्रीरो भव। ओम दीपो ज्योतिर्परं ब्रह्म दीपो ज्योति जनार्दनं दीपो हर्तु मे पापा संध्या दीप नमो सुधा शुभं करोति कल्याणम् आरोग्यं सुख संपदां शत्रु बुद्धि विनाशं च दीपो ज्योतिर्नमो गोलू मोलू।